श्री सूक्ताम्। ओम हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मा देवीर्जुस्तां। कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियां। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये। अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः। तस्य फलानि तपसा नुदन्तु मायान्तराजास्य वाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्यामणिना सह। प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियां। मनसः काममाकोतिं वाचः सत्तमसेमहि। पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासयिमे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे। निचदेवीं मातरं श्रियं वासयिमे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यादाजमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम्। अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि। मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्
आकेकरस्थिगकनेन्यगपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतितदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालय कन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टिमम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्ननानि दुरिताहरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत् कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविता श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं
गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवै श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजास्य वाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियां मनसः काममाकोतिं वाचः सत्तमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासयिमे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे निचदेवीं मातरं श्रियं वासयिमे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाजमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकीकरस्थिगकनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला
कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतितदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालय कन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशय श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियां देवीमुपहवये श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां
तामिहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसा नुदन्तु मायान्तराजास्य बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियां मनसः काममाकोतिं वाचः सप्तमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासयिमे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे निजदेवीं मातरं श्रियं वासयिमे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाजमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकीकरस्थिगकनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय
प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतितदिह मन्थरमेक्षणार्धं मन्दालसं च मकरालय कन्यकाया दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टिमम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशय श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तव सोऽधिजातो
वनस्पतिस्तौ वृक्षो अथ बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तराजास्य बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीम् ईश्वरीं सर्वभूतानां ताम्योपहवे श्रियां मनसः काममाकूतिं वाचः सप्तमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयिमि कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे निचदेवीं मातरं श्रियं वासयिमि कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाजमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकीकरस्थिगकनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालयकन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम्
अस्मिन्न किंचन विहंगसि सौविषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टिमम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृतमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशया श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियां देवीमुपहवये श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजास्य वाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे
सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्विग्रहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां ताम्युपहवे श्रियां मनसः काममाकूतिं वाचः सत्तमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयिमि कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे निचदेवीं मातरं श्रियं वासयिमि कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाजमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकीकरस्थिगकनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते
दृष्टिः प्रहिष्टिकमलोदरदीप्तिरेष्टां पुष्टिं कृपिष्टिमम पुष्करवेष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशया श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजास्य वाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियां मनसः काममाकोतिं
वाचः सप्तमसि महि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासयिमि कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे निच देवीं मातरं श्रियं वासयिमि कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाजमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिगकनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टिमम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै
तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशां कलयन्तु मान्ये यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशया श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसानुदन्तु मायान्तराजास्य वाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकोतिं वाचः सत्तमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासैमि कुले मातरं पद्ममालिनीं आपः सृजन्तु सिघ्नानि
चिकीलितवसमे गृहे निच देवीं मातरं श्रियं वासयिमे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्यो अश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिगकनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरेष्टां पुष्टिं कृपिष्टिमम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै
नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशां कलयन्तु मान्ये यत् कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताः श्रीसूक्ताम् ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवीर्जुस्तां कांसोस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अहं प्रपद्ये अलक्षिर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षो अथ विल्लवः तस्य फलानि तपसा नुदन्तु मायान्तराजास्य वाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सोत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकोतिं वाचः सप्तमसीमहि पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासैमि कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिघ्नानि चिकीलितवसमे गृहे निच देवीं मातरं श्रियं वासैमि कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं
सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अस्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरवेद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकीकरस्थिककनेन्यकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदाललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतित्तदिह मन्थरमेक्षणार्धम् मन्दालसं च मकरालय कन्यकाय दध्यादयानुपवनो द्रविडाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायणप्रयणिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिविष्टिपपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टिमम पुष्करविष्टिराय गिरिदेवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि
मामेव मातर्निशां कलयन्तु मान्ये यत् कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशयाः।